तस्मै गणाधिपतये नमः। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्तेषां मङ्गलं येषां हृदयस्थो भगवान् मङ्गलायस्तनो तदेव लगनं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते सिंदृगं स्मरा लाभस्तेषां जयस्तेषां कुतस्तेषां परादय येषामिन्द्रवरश्यामो हृदयस्थो जनार्दन यत्र योगेश्वरः कृष्णो यत्र पार्थो ज्योर्भूतिर्दुर्वाणी धर्मतिर्मम अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं महाम्यं स्मृते सकलकल्याणम् पुरुषं तमजं नित्यं भजामि शरणं हरिं सर्वेष्वारम्भकारेषु त्रयस्त्रे भुवनेश्वर देवासुन्दरा शुद्धिं ब्रह्मेशार्जनार्दना विश्वेशं माधवं तुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गा भवानी मणिकर्णिकां वक्रतुण्डमहाकाय